सुमनस वन्दित सुन्दरि माधवी चन्द्र सहोदरि हेममये मुनिगण वन्दित मोक्ष प्रदायिनि मञ्जुळभासिनि वेदनुते पङ्कजवासिनि देव सुपूजित सद्गुणवर्षिणि शान्तिनुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि परिपालय माम् आदिलक्ष्मि परिपालय माम्। ओम लक्ष्मी देव्यै नमः। बंधुगण, आज पवित्र माघ मास शुक्लपक्ष प्रथम गुरुवार। एही मासरे माँ लक्ष्मींकर पूजा अर्चना कले जीवन रे सुख समृद्धि आसीथाए। मान्यता अछि कि एही मासरे माँ लक्ष्मींकर पूजा कले मंत्र जप किंबा श्रवण कले आर्थिक संकटରୁ मुक्ति मिलिथाए। एही मास स्नान दान एवं पूजा पाठ करबा पई बहुत शुभ माना जाए। मान्यता अछि कि एही मासरे विधिपूर्वक पूजा कले जीवन रे थिबा समस्त कष्ट दूर होइथाए। तेणु बंधुगण, एही शुक्लपक्षरे पूजा करिले मांकर मंत्र जप कले ताहा अत्यंत फलप्रद होइथाए, मांकर कृपा प्राप्ति होइथाए। तेणु बंधुगण, माँ लक्ष्मीଙ୍କ कृपा प्राप्ति ପାଇଁ ଆସନ୍ତୁ ଏହି ମନ୍ତ୍ରକୁ ଶ୍ରବଣ କରିବା। ତାହା ପୂର୍ବରୁ ସନାତନ ଧର୍ମ ସହିତ ଯୋଡ଼ି ହୋଇ ରହିବା ପାଇଁ ଲିସା ମହାନ୍ତି ମୋଟିଭେସନାଲ ଲାଇଫ୍ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରି ଭିଡ଼ିଓକୁ ଗୋଟିଏ ଲାଇକ୍ କରିଦିଅନ୍ତୁ ଏବଂ କମେଣ୍ଟରେ ଜୟ ମା ଲକ୍ଷ୍ମୀ ନିଶ୍ଚୟ ଲେଖନ୍ତୁ। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्री महालक्ष्मी नमः। ॐ क्लीं श्री श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्मी धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः। ॐ क्लीं श्री आद्यलक्ष्म्यै धनप्रदायै भक्तिप्रदायै सूतप्रदायै श्रीमहालक्ष्म्यै नमः।